व्याख्या मुद्रां करसरसिजैः पुस्तकं शङ्खचक्रे बिभ्रद्भिण्डस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतविशदैरंशभिः प्लावयन्माम् आविर्भूयाद्दनघमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृत शौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृतशौर्यमिति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते एतस्मिन् महाभाष्यव्याख्याने। मान्याः साम्प्रतं महाभाष्यस्य पञ्चमाध्यायस्य चतुर्थपादः चलति। तत्र अद्य विभाषाञ्चेरधिक स्त्रियां न च स्त्रियामय एकस्य सकृच्च इत्येतेषां सूत्राणां व्याख्यानं भवति। पूर्वदिने पादशतसङ्ख्यादिर्वीप्सायां बुल्लोपश्च स्थूलादिभ्यः प्रकारवचने कन् अनत्यन्तगतवक्तात् न सामि वचने अषडक्षाशितङ्ग्वलङ्कर्मालं पुरुषाद्युत्तरपदार्थः इत्येतेषां सूत्राणां व्याख्यानं जातमासीत्। अत्र अषडक्षाशितङ्ग्वलं कर्मालं पुरुषाद्युत्तरपदार्थः इति सूत्रस्य विषये अतीव शोभनः विचारः जातः आसीत्। तत्र कैयटः अपि सम्यक् एतस्य सूत्रस्थभाष्यस्य व्याख्यानं कृतवान्, स्वीयं नूतनं विचारमपि प्रस्तुतवान्। यतोहि अध्युत्तरपदात् प्रत्ययविधेः अनुत्पत्तिः पूर्वं विचारिता, यतोहि तत्र विग्रहः न भवति। तद्धित् प्रत्ययस्य विषयत्वं दृश्यते यत् पूर्वं विग्रहः भवति, लौकिक विग्रहः अनन्तरम् अलौकिक विग्रहः अनन्तरं तत्र प्रत्योत्पत्तिः भवति। अतएव भाष्यकारः अपि कथितवान् विग्रहपूर्विका तद्धितोत्पत्तिः, अत्र अध्युत्तरपदेन सह विग्रहः न दृश्यते इति एवं विचारितम्। एतद्विषये कैयटः अपि कथितवान् यत् अन्यत्र विग्रहपूर्विका वृत्तिः दृश्यते, यथा यावः यावकः, यत्र तु विग्रहः न इष्यते तत्र नित्यग्रहणं क्रियते, यथा अक्तिर्मम नित्यम्, अत्र नित्यमिति पदं दत्तं वर्तते। किन्तु अत्र तद्धित प्रकरणे महाविभाषाधिकारः वर्तते। समर्थानां प्रथमाद् वा इत्यरूपेण वा इत्यस्य महाविभाषाधिकारः। तो महाविभाषाधिकारस्य अत्र न किंचित निवर्तकम् अस्ति, अतः विग्रहः भवितुमर्हेत्, किन्तु स विग्रहः अत्र न दृश्यते इति धिया अत्र भाष्यकारः कथितवान्। अत्र विग्रहाभावात् अत्र तद्धितोत्पत्तिः न भवितुमर्हति अध्युत्तरपदात् इति उक्तमस्ति। यद्यपि अत्र एतद्विषये भाष्यकारः अग्रे इत्थमपि कथितवान् यत् तत्र महाविषादाधिकारपक्षे वाक्यं भवति, अतः तत्रेदमिति साधि नर प्रत्ययः कथनीयः, राजनीदं राजाधीनम् एव रूपेण तत्र कथनीयमासीत् इति व्याख्यातवान् भाष्यकारः। तद्विषये अत्र भाष्यकारः तत्र आक्षेपं कृतवान् यत् साधीनर इति क्रियते, सकारस्य संज्ञा कथं भवितुमर्हेत्, यतोहि प्रत्ययादेः केवलं चवर्गटवर्गानां मूर्धन्यषकारस्य तालव्यषकारस्य
लकारस्य कवर्गस्य एव इति संज्ञा भवति, न तु समेषां भवति। अतः अत्र सकारस्य इति संज्ञा कथं भवितुमर्हति? अय्ये च श्रेयधीनः भ्वधीनः इत्यङ्गस्य एवम् अङ्गौ अत्र कथं स्याताम् एवं रूपेण अत्र विचारः सञ्जातः। तत्र भाष्यकारः समाहितवान् भवतु नाम एतादृशी स्थितिः वर्तते इति चेत् अत्र वयं न्यासं तत्र यथा न्यासम् अर्थात् यथा सूत्रस्य स्वरूपं तथैव वयं स्वीकुर्मः तत्स्वरूपं। यद्यपि अध्युत्तरपदात् प्रत्ययविधानानुत्पत्तिः विग्रहभावात् प्राप्नोति, तथापि तत्र कश्चन दोषः नास्ति। कथं नास्ति? यतोहि अत्र कारणं वर्तते एवं भूतं येन तत्र विग्रहः न भवति। तत्कारणं वर्तते अत्र नित्यप्रत्ययः। कदापि प्रकृतिः या वर्तते सा प्रत्ययं विना न तिष्ठति। अस्मात् हेतोः अतः अत्र तथा उच्यते। तत्र केवलं भूताः प्रत्ययाः नित्याः भवन्ति, कदाचिदपि तत्र प्रत्ययविरहितं स्वरूपं तस्य प्रकृतिरूपं न दृश्यते। तदा भाष्यकारः समाहितवान् तमादयः प्राक्कल, अर्थात् तत्र तमप्रत्ययः तरप्रत्ययः इत्यादाय अत्र एकं सूत्रं वर्तते अवेक्षणे कन्, ततः प्राक् ये प्रत्ययाः सन्ति ते नित्याः भवन्ति इति कृत्वा तत्र नित्यप्रत्ययः। एवमेव यादयः प्राग्गुणः, अत्र यादयः प्राग्गुणः अत्र ज्ञ इति प्रत्ययमादाय पुन इति प्रत्ययं यावत् ये प्रत्ययाः कथिताः सन्ति। तत्र यादयः प्रत्ययाः के सन्ति, कस्मात् भवन्ति इत्यपि विचारणीयं वर्तते। तदा उच्यते यत् अत्र यादयः प्रत्ययाः ये सन्ति तत्र सूत्रं वर्तते पुगायो ग्रामणी पूर्वात् इति सूत्रमस्ति। तस्मात् यः प्रत्ययः प्रारभ्यते अनन्तरं यत्र बुनुप्रत्ययः तावत् यावत् अत्र प्रत्ययाः भवन्ति। यादयः प्रत्ययः क्षम्यतां, तत्र तो यादयः प्रत्ययाः एव रूपाः ते पादशतस्य संख्यादेर् बीप्सायां बुन् लोपश्च इति बुन् प्रत्ययं यावत् एतेषां तथा स्थितिः वर्तते। एवमेव आमादयः प्राङ् मयटः, यादयः प्राङ् मयटः, अत्र मयट् प्रत्यय प्राक् अत्र आमादयः प्रत्ययः एते भवन्ति इत्युक्तं वर्तते। एवमेव बृहति जात्यन्ताः समासान्ताश्च, बृहति जात्यन्ताः प्रत्ययाः ये भवन्ति, ये च समासान्ताः प्रत्ययाः समासान्ताः इत्यधिकारे भवन्ति, तेऽपि प्रत्ययाः नित्याः सन्ति। एवं एतेषां प्रत्ययानाम् अत्र गणना कृता वर्तते। केचन नित्याः प्रत्ययाः वर्तन्ते। अत्र यदुक्तं पूर्वमेव अत्र आम् प्रत्ययः भवति किमेतिङ् अव्ययाघादां दां व द्रव्य प्रकर्षे इत्यतः आम् प्रत्यारभ्य मयट् प्रत्यय विधायकं सूत्रं वर्तते तत्प्रकृत वचने मयट्। तो इति यावत् यानि सूत्राणि सन्ति तत्र मयटः प्राक् सर्वे प्रत्ययाः अत्र नित्याः भवन्ति इत्युक्तं वर्तते। एवं
बृहति अत्र यदुक्तं बृहति जात्यन्ताः, तो बृहति जात्यन्ताः प्रत्ययाः के सन्ति येषाम् अत्र विवरणं प्रस्तूयते तद्विषयेऽपि यत्र चिन्तनं करणीयं वर्तते। तत्र अत्र बृहति इत्यस्य तात्पर्यं वर्तते अत्र किमे तत्र अत्र बृहति इति शब्देन बहुवचन निर्देशात् एतत् सूत्र विहितस्य खस्य ग्रहणं भवति। अर्थात एतत् सूत्रं यद् वर्तते अत्र अषडक्षा शीतं ग्वलं कर्मालं पुरुषाधित्तरपदात् खः इति एतस्य ग्रहणं वर्तते। अतः अत्रापि तथैव वक्तव्यम् एवं रूपेण अत्र भाष्यकारः कथितवान्। एवं समासान्त प्रत्यय समासान्तः इति अधिकारसूत्रं वर्तते। तदधिकारे ये प्रत्ययाः कथिताः सन्ति तेऽपि नित्याः भवन्ति इति कथनस्य आशयः। एतद्विषये अत्र नागेशः किञ्चित् वदति। यतोहि या पंक्ति अत्र आगता तत्र प्रदीप ग्रंथे अवेक्षणेकन इत्यस्मात् कनः प्राक् शुक्लः इत्युक्ते सामान्य शब्दत्वात् प्रकर्षस्थानावगमात् प्रकर्षाद्युपाधि द्योतनाय आवश्यक प्रयोज्यास्तमादाय इति सामर्थ्यात् ते नित्याः इत्युक्तवान् कैयटः। तद्विषये अत्र कथयति नागेशः सामान्य बोधकात् अस्मात् शब्दात् प्रकर्ष अनवगमात्। अर्थात यह सामान्य शब्दः प्रयुक्तः वर्तते तेन सामान्य बोधः एव भवति, प्रकर्षस्य अर्थस्य बोधः न भवति। कुत्रचित् सामान्य शब्दात् इत्यस्य स्थाने सामान्य शब्दत्वात् इत्यपि कैयट ग्रंथे पाठः वर्तते। सामर्थ्यात् ते नित्याः इति तु चिन्त्यमेव इति कथयति नागेशः। प्रकरणादि सत्त्वे तन्मात्रादपि तादृक् बोधस्य वक्तुं शक्यत्वात्। किन्तु शुक्लः शब्दः अपि केवलं न सामान्य शब्दः, अत्र प्रसंगवशात् प्रकरणादिवशात् तन्मात्रादपि तादृशबोधः भवितुमर्हति इति तात्पर्यं वर्तते। एवं तुल्यनीयात् पाशादीनामपि नित्यत्वापत्तेः तस्मात् भाष्य उक्त्या वाचनिकम् एषां नित्यत्वं बोध्यम् इति अत्र उक्तवान्। अग्रे तावत् एतत् सूत्रस्य व्याख्यानावसरे भाष्यकारः प्रतिपादितवान् यत् वस्तुतः अत्र प्रत्ययविधिः न उपालभ्यते, अपि तु केवलं प्रकृतिः उपालभ्यते। अध्युत्तरपदा प्रकृतिः नास्ति। कथं नास्ति, किं कारणं तत्र वर्तते? तत्र उक्तवान् भाष्यकारः तस्य विग्रहः न दृश्यते विग्रहाभावात्। यतोहि समास प्रवृत्तिः अपि विग्रहपूर्विका भवति, न च अधिना क्वचित् विग्रहः दृश्यते इति कृत्वा अत्र समासः कथं स्यात्। एतद्विषये कैयटः कथयति प्रकृत्यभावात् प्रत्ययोऽपि न प्राप्नोति। एतच्च शौण्डादिषु अधिशब्दस्य पाठम् अनपेक्ष उच्यते। अर्थात् अधिशब्दस्य पाठम् अनपेक्ष अत्र उच्यते। तदा उच्यते भवतु नाम तत्पुरुष समासः न भवतु, बहुव्रीहि समासः भवतु। तदा प्रश्नः भवति किमर्थमत्र बहुव्रीहि समासः अङ्गीक्रियते भवता। उच्यते भवति कश्चित् अस्वपद विग्रहोऽपि बहुव्रीहि। स्वपद विग्रह अस्वपद विग्रह। अस्वपदः विग्रह अर्थात् तत्र विग्रह केनचित् अन्येन भवति, लौकिक विग्रहः। समासश्च केनचित् अन्येन भवति इति कृत्वा अस्वपद विग्रह। स्वपद विग्रह अर्थात् समास घटक पदेन सह तस्य विग्रहः नास्ति।
अपि तु भिन्नपदेन विग्रहः किन्तु समासः समासघटकपदेन भवति इति कृत्वा तथा उक्तं वर्तते। यथा शोभनं मुखम् अस्याः इति सुमुखी, अत्र सुशब्दस्य प्रयोगः नास्ति, अपि तु शोभन शब्दस्य प्रयोगः वर्तते। तो शोभनं मुखम् अस्य इति शोभन शब्देन विग्रहः, समासस्तु सु इति पदेन, अतः अत्र असौपद विग्रहः इति वक्तुं शक्यते। तदा उच्यते एवं न शक्यं। कथं? यतो हि महत् अधीनम् इति आत्मकपो प्रसिज्येताम्। अत्र महत् अधीनम् इत्यत्र महत् शब्दात् इत्यत्र तत्र आत्मं स्यात्, अधीनम् इत्यत्र कप् स्यात्, मदधीनम् इति समासे सति। एवं अत्र आत्मकपो प्रसिज्येताम्। तदा उच्यते भवतु नाम तर्हि न तत्पुरुष समासः न वा बहुव्रीहि समासः, अव्ययीभावः समासः अत्र अस्माभिः स्वीक्रियते। यदा अव्ययीभाव समासः स्वीकरणीयः तदा उच्यते यदा अव्ययीभाव समासः भवतः स्वीकृतः स्यात् तर्हि अधि इति अव्ययस्य पूर्व निपातः स्यात्। तर्हि कथम् अत्र प्रक्रिया भवितुमर्हति? तदा उच्यते यदा एवं भवान् वदति तर्हि राजदन्तादिषु पाठः करिष्यते। राजदन्तादिषु परम निपातः भवति इति कृत्वा तथा भवितुमर्हेत्। रामाधीनम् इत्यादि स्थलेषु भाष्यकारः एतद् विषये कथयति, अथवा सप्तमी समासः अयम् अधिशौण्डादिषु पठ्यते। अथवा अत्र शौण्डादिषु एतस्य पाठः स्वीक्रियते, तेन सप्तमी समासः भवितुमर्हति। रामे अधीनः इति रामाधीनः एवं रूपेण अत्र भवितुम् अर्हति समासः। अत्र यदेवं विचारः भाष्यकारस्य सञ्जातः वर्तते, तत्र कैयटोऽपि सम्यक् व्याख्याति। एवं कैयटविषये किञ्चित् व्याख्यानं नागेशस्यापि वर्तते, तस्य अस्माभिः ज्ञातव्यमस्ति। अत्र एवं तर्हि बहुव्रीहिरिति इति भाष्यप्रतीकमादाय कैयटः कथयति, वृत्तिविषये ससाधन क्रियावाचित्वात् अधिशब्दस्य राजा अधिकृतः यस्मिन् तद राजाधीनम् इत्यादौ बहुव्रीहिः करिष्यते। विशेषणत्व विवक्षया च राजादीनां पूर्वनिपातः। यदि तु अत्र खट्वादिवत् अत्र राजानम् अधिगतः इति राजाधीनः एवं रूपेण अत्र प्रयोगः क्रियते, तदा तत्पुरुषः क्रियते, तदा अधेः पूर्वनिपातः स्यात्। यद् अग्रे उक्तं वर्तते आत्मकपौ प्रसज्येत्, कप् अत्र स्यात्, तत् कथम् अत्र उक्तं वर्तते? उच्यते तस्मिन् विषये शेषाद् विभाषा इति सूत्रेण अत्र कप् प्रत्ययः स्यात् इति कथनस्य आशयः। अग्र तस्मिन् च सति अध्युत्तर पदत्वाभावात् ख प्रत्ययः एव न स्यात्। एवमपि अधेरिति यथा अधि स्त्री तदार्थ अव्ययीभाव समास स्यात्, तो अधित्यस्य पूर्वनिपातः स्यात्, तो अध्युत्तर पदात् इति स्वरूपं न स्यात्। यदुक्तम् अत्र यतो हि अत्र अधेः पूर्व तत्र अव्ययीभावे कृतेपि अधेः पूर्वनिपातः न प्राप्नुयात्, तदा उच्यते अत्र राजदन्तादिषु पाठः करिष्यते, अतः अत्र परनिपातः भवितुमर्हति। एतस्मिन् विषये कैयटः चिन्तयति, ननु विभक्त्यर्थवृत्तेः अधेः अव्ययीभावः विधीयमानः अधिकरणप्रधानः स्यात्, न आधेयप्रधानः। तदा उच्यते नैष दोषः, साहचर्यात् आधेयप्रधानोऽपि भविष्यति। ख प्रत्येकते कृते च कुटीरादिवत् यथेष्टं लिंगसंख्यं भविष्यति। राजदन्तादिषु च आधेय अधिः इत्येवं विशेष्य पठितव्यं। तेन अधिस्त्री इत्यादौ अधिकरण प्रधानत्वे
अधेः परनिपाता भावः पूर्वनिपातः न भवितुमर्हति इति उक्तं वर्तते। अग्रे यत् अत्र एतस् विषये स्वीकृतवान् भाष्यकारः यत् अधि इत्यस्य सौण्डादिषु गुणपाठः तत् कथम्? तदा उच्यते अधिरीश्वरे इत्यधे कर्मवचनीयत्वात् यस्य चेसर्वचनम् इति सूत्रेण सप्तम्यन्ता राजादयः अधिना समस्यन्ते एवं च वाक्यमपि भवति। तेन अधिब्रह्म दत्ते पंचालाः एवं राजन्यधिराजाधीनम् एवं रूपेण अत्र प्रयोगः स्यात्। वृत्तिविषये च अधिशब्दः ईशितव्ये वर्तते अथवा अधिकरणे एव सप्तमी अत्र वर्तते। वृत्तिविषये च ससाधन क्रियावचनः अधिः न तु वाक्ये स्वपदेन विग्रहः न तु वाक्ये इत्यस्वपदेन विग्रहः राजनि अधिकृतं राजाधीनं राजायत्वम् एवं रूपेण अत्र समासः करणीयः। तो इत्थम् एतस्य व्याख्यानं कृतं वर्तते। यतो हि एतस्मिन् सूत्रे तावत् अन्यत्र दोषः नास्ति, किन्तु अध्युत्तर पद विषये अत्र दोषः। तत्र राजाधि इति पदं कथम् अत्र पृथक्तया प्राप्नुयात् तद्विषये अत्र समाहितवान्। यत्र केवलम् अधि नास्ति अपितु अधिकृत अर्थे अधिशब्दः वर्तते। राजनि अधिकृतं राजाधीनं राजायत्वम् एव रूपेण राजनि अधिकृतम् इति राजाधि तस्मात् राजाधि शब्दात् अत्र ख प्रत्यय कृते सति राजाधीनं राजाधीनः वा इति भवितुम् अर्हति इति सम्यक्तया अत्र प्रतिपादितवान् कैयटः भाष्यग्रन्थम्। अत्र साहचर्यात् इति प्रतीकमादाय, यतो यत्र साहचर्य इति शब्दः पठितः वर्तते तत्र कैयट ग्रन्थे। तत्र साहचर्य इति शब्दः कुत्र पठितः वर्तते कैयट ग्रन्थे? तदा तत्र उच्यते यत् अत्र कैयटः अत्र कथयति वृत्तिविषये चाधिशब्दः ईशितव्ये अत्र कथितमस्ति। अत्र साहचर्य इति शब्दस्य यत्र कथनमस्ति तद्विषये अत्र चिन्तयति किञ्चित् भाष्यकारः, क्षम्यतां, तत्र उद्योतकारः चिन्तयति। किं चिन्तयति तद्विषये? अत्र कथयति यत् अधिकरणत्व शक्तेः आधेया विना भावेन सा तत्सहचरिता इति तया ध्येयं लक्ष्यम् इति भावः। साहचर्यात् इत्यस्य तात्पर्यम् अत्र वदति। यतो हि अत्र कैयटः तत्र उक्तवान् साहचर्यात् आधेय प्रदानः भविष्यति इति। साहचर्यात् आधेय प्रदानः कथं स्यात् इति विषये अत्र प्रतिपादयति। अधिकरण शक्तेः आधेयता विना भावेन, तत्र आधेयता आधेया विना भावेन अधिकरण शक्तेः अर्थात आधेयं विना अधिकरणत्वं संभवं नास्ति इति सहचरितेपि तथा ध्येयं लक्ष्यम् इति कथनस्य आशयः। ननु लक्षणया आधेय प्रधानत्वे स्वगतलिंगात् त्यागात् शक्ति प्रधाने साम नपुंसकत्वैव सत्त्वेन खान्तमपि नपुंसकम् इति विषये तत्र कूटीरादिवद् व्यवस्था इति अत्र सूचितवान्। अधिकमग्रे तत्र नास्ति। तो एवं एतस् सूत्रस्य पुनः अस्माभिः विचारः कृतः। यतो हि अत्र कैयट ग्रन्थस्य विषये विचारः पूर्वदिने नैव जातः आसीत्। अद्य यत् सूत्रम् अस्माकं समक्षं वर्तते तदस्ति विभाषाञ्चे रदिक् स्त्रियाम् इति। विभाषाञ्चे रदिक् स्त्रियाम् इति सूत्रविषये काशिकाकारः कथयति अंचत्यन्तात् प्रातिपदिकात् अधिक स्त्रियां वर्तमाना स्वार्थे विभाषा ख प्रत्ययः भवति। अत्यन्तात् अर्थात अत्यन्तं प्रातिपदिकं भवेत्। यथा प्राग इति, प्रत्यक् इति, उदक इति एते शब्दाः, प्राग प्रत्यक् उदक अवाक् एते सर्वे शब्दाः
अच्यन्तन्ताः वर्तन्ते। तो अञ्चन्त्यात् प्रातिपदिकात् अधिक यदा दिग् अर्थे एते न स्युः तदा स्त्रियां वर्तमानात् ते स्त्रियां वर्तमानाः स्युः तदा स्वार्थे अत्र वैकल्पिकः ख प्रत्ययः भवति। यदा इति प्राक् इति वर्तते। अयं प्राक् शब्दः तत्र दिशावाची नास्ति, अपि तु तत्र पुरातनवाची वर्तते। तो अत्र प्राक् इति शब्दात् अनेन सूत्रेण विकल्पेन अत्र ख प्रत्ययः भवति। यदा ख प्रत्ययः तदा प्राचीनम् इति शब्दः सिद्ध्यति, यदा प्रत्ययः न भवति तदा प्राक् इति सिद्ध्यति। एवं अर्वाक् इति अर्वाचीनम् इत्यपि तथैव वर्तते। अत्र अधिक स्त्रियाम् इति कथम् उक्तम्? तो प्राची दिक् प्रतीची दिक्। एवं अत्र प्राची इति शब्दः प्रतीची इति शब्दः दिग्वाची वर्तते। अतः अत्र ख प्रत्ययस्य प्राप्तिः न भवितुमर्हति। तत्र प्रश्नः भवति दिग्ग्रहणं किमर्थं कृतं वर्तते? दिग्ग्रहणम् एतदर्थं कृतं वर्तते यद् यदा दिग्वाची भवति तदा तत्र प्रत्ययः न भवेत्। यथा अत्र प्राचीना ब्राह्मणी अत्र वर्तते। अत्र दिग्ग्रहणम् अतएव कृतं वर्तते यत् यत्र दिग्वाची शब्दः नास्ति तत्र स्यात्। यदा अत्र प्राचीना ब्राह्मणी अत्र प्राक् शब्दः अत्र दिशावाची नास्ति, तस्मात् हेतु अत्र भवति। यदा दिशावाची तदा न स्यात्। अतएव अत्र अधिक स्त्रियाम् इत्युक्तं वर्तते, न तु दिक् स्त्रियाम्। तो प्राचीना ब्राह्मणी अवाचीना शिखा। स्त्रीग्रहणं किमर्थं वर्तते? प्राचीनं दिग्रमणीयम् स्त्रियां वर्तमानात्। अत्र स्त्रियां वर्तमानं नास्ति, अतः अत्र तत्र न स्यात्। तो प्राचीनं दिक् रमणीयम् उदीचीनं दिग्रमणीयम्। तो अत्र अच्यन्त्याः स्त्रियां वर्तमानः दिशेव दृश्यते इति मत्वा अत्र प्रश्नः। तो अत्र प्राचीना ब्राह्मणी इत्यत्र क्रिया निमित्तकः देशकाल निमित्तको वा ब्राह्मण्यां स्त्रियां वर्तते, न तु दिग् विषये वर्तते। एवं स्त्रीणां विषये स्त्रीग्रहण विषये चिन्तनं वर्तते। अत्र अच्यन्तः शब्दः दिग्वृत्तिः यदा स्त्रीलिंग एव मन्यते तदा अयं स्यात्, किन्तु अयं शब्दः तत्र नपुंसकलिङ्गोऽपि दृश्यते इति कृत्वा अत्र स्वभावदेव अत्र नपुंसकत्वम् अत्र जातम्। अत्र प्राचीनम् उदीचीनम् इति प्रयोगः अत्र वर्तते। एतद्विषये भाष्यकारः कथयति यत् पूर्वं प्रदीपकारः एतत् सूत्रस्य विषये पूर्वभूमिकायां कथयति इह विभाषा ग्रहणं पूर्वस्य विधेः नित्यत्व ज्ञापनार्थम्। पूर्वः यः विधिः नित्यः इति ज्ञापनार्थं विभाषाञ्च रदिक स्त्रियाम् इति सूत्रे तत्र विभाषा ग्रहणं कृतं वर्तते। कथमिति? द्वयोः विभाषयोः मध्ये नित्याः विधयः, द्वयोः विभाषयोर्मध्ये ये विधयः ते नित्याः भवन्ति। अत्र अस्ति एवं रूपेण यत् अत्र पूर्वं तत्र अधिकारत्वेन महाविभाषा वर्तते, अत्र विभाषा इत्यपि वक्तुं वर्तते। अतएव अत्र उक्तं यत् विभाषाग्रहणं पूर्वविधेः नित्यत्व ज्ञापनार्थं वर्तते। द्वयोः विभाषयोः नित्या विधयः इति अयं न्यायः प्रवर्तते। अत्र प्रश्नः भवति विभाषाञ्चे रदिक् स्त्रियाम् इति सूत्रे अधिग्रहणं किमर्थं वर्तते इति विषये अत्र चिन्तयति भाष्यकारः। अस्त्रियाम् इति यति उच्यमाने प्राचीना ब्राह्मणी अवाचीना शिखा
इत्यत्रापि प्रसज्येत। अत्र क्रिया निमित्तकः देश काल निमित्तकः अत्र ब्राह्मण्यादौ अत्र स्त्रियां वर्तते। अतः अत्र ख प्रत्ययस्य प्रतिषेधः भवति, अतः ख प्रत्ययः अत्र जायते अनेन सूत्रेण। प्रश्नः पुनः भवति अत्र दिग्ग्रहणं स्त्रीग्रहणं किमर्थं कृतं? न यावता दिक्शब्दः स्त्रीविषयः एव, दिक्शब्दः स्त्रीविषयः एव, अतः स्त्रीग्रहणस्य का आवश्यकता वर्तते? तदा उच्यते एवं नास्ति। कदाचित् दिक्शब्दः स्त्रीभिन्नेऽपि लिङ्गे वर्तते, यथा प्राक् प्राचीनं प्रत्यक् प्रतीचीनम् उदक उदीचीनम् अत्र नपुंसकलिङ्गे वर्तते। समाध्येतुः अत्र स्त्रियामेव स्यात् अन्यत्र न स्यात्, तदर्थम् अत्र कृतं वर्तते। यथं भाष्यकारः एतस्य सूत्रस्य व्याख्यानं कृतवान्। अग्रे तावत् सूत्रं वर्तते णचः स्त्रियामय इति सूत्रमस्ति। णच स्त्रियामय इति सूत्रस्य व्याख्यानं कुर्वन् अत्र काशिकाकारः कथयति यत् कर्मव्यतिहारे णच स्त्रियाम् इति विहितः णच तदन्तात् स्वार्थे अय प्रत्ययः भवति। कर्मव्यतिहारे णच स्त्रियाम् इति सूत्रेण विहितः यः णच प्रत्ययः तदन्तात् णच प्रत्ययान्तात् स्वार्थे अय प्रत्ययः भवति। स्त्रियां विषये यथा अत्र व्यावक्रोशी व्यावहासी इति शब्दः वर्तते। अत्र व्यावक्रोश शब्दात् व्यावहास शब्दात् णच प्रत्ययान्तात् अत्र अय प्रत्ययः भवति। अत्र ङीपि सति व्यावक्रोशी व्यावहासी इति भवति। अस्ते स्त्रीग्रहणं किमर्थम् इति विचिन्त्य अत्र काशिकाकारः अत्र कथयति यावता णच स्त्रियामेव विहितः ततः स्वार्थिकाः तत्रैव भविष्यति। यावता णच स्त्रियामेव विहितः ततः स्वार्थिकाः तत्रैव भविष्यति। एवं तर्हि एतत् ज्ञापयति स्वार्थिकाः प्रत्ययाः प्रकृतितः लिंगवचनानि अतिवर्तन्ते इति ज्ञापनं भवति। तेन गुडकल्पा द्राक्षा तैलकल्पा प्रसन्ना देव एव देवता इत्येवमादि सर्वम् उत्पन्नं भवति, सर्वमपि सिद्धं जायते। एवं तत्र एतस्य विषये अत्र प्रतिपादितवान् भाष्यकारः। एतद्विषये भाष्यकारः किञ्च सामान्येनैव एतस्य व्याख्यानं करोति। सः कथयति स्त्रीग्रहणं किमर्थं न स्वार्थिकः अयम्, येन तत्र स्त्रीग्रहणस्य आवश्यकता स्यात्। उचिते स्वार्थिकाः च प्रकृताः लिङ्गवचनानि अनुवर्तन्ते। ये स्वार्थिकाः प्रत्ययाः भवन्ति ते प्रकृतिसम्बन्धिनमेव लिङ्गं वचनं च अनुवर्तयन्ति, अर्थात् तदेव गृह्णन्ति। एवं तर्हि सिद्धे सति अत्र स्त्रीग्रहणं पुनः कथं कृतं वर्तते तद्ज्ञापयति आचार्यः। स्वार्थिकाः अतिवर्तन्ते अपि लिङ्गवचनानि, स्वार्थिकाः अपि लिङ्गवचनानि अनुवर्तन्ते अतिवर्तन्ते। स्वार्थिका लिङ्गवचनानि तत्र न भवितुम् अर्हन्ति तया रीत्या। एवं रीत्या अत्र कथं वर्तते अतिवर्तते अतिक्रमणमपि कुर्वन्ति। प्रश्नः भवति किमेतस्य ज्ञापने प्रयोजनं वर्तते? उच्यते गुडकल्पा द्राक्षा तैलकल्पा प्रसन्ना वयस्कल्पाय बागुः एतेषां प्रयोगाणां सिद्धे अत्र स्त्रियाम् इति कथनं वर्तते। एते स्त्रियामेव अयं प्रत्ययः भवति, अन्यत्र न भवति इत्यर्थः। इत्थम् एतस्य सूत्रस्य विषये व्याख्यानम् अत्र सञ्जातम्। अग्रे तावत् सूत्रं वर्तते एकस्य सकृच्च। एकस्य सकृच्च इति सूत्रविषये अत्र पूर्वं काशिकाकारः एतस्य विषये किं वदति वयं पश्यामः। काशिकाकारः कथयति यत् एक शब्दस्य सकृति इति अयम् आदेशः भवति। सुच च प्रत्ययः भवति क्रियागणने। अयं सुच प्रत्ययः कृत सुच इति प्रत्ययस्य अवादत्वेन पठितः वर्तते। किन्तु अत्र यतो हि कृत सुच प्रत्ययः क्रियाभ्यावृत्ति गणने भवति, अत्र तु क्रियाभ्यावृत्ति गणनं नास्ति।
तथापि तद्भवति संभव विना सकृत भुंक्ते सकृत अधीते एकः पाकः इत्यत्र न भवति। अत्र अत्रापि सकृत प्रत्ययः स्यात् एकः पाकः इत्यत्रापि सकृत पाकः उच्यते अत्र न भवति। कथम् एतस्मिन् विषये अनभिधानात् यतोहि कुत्रापि एवं भूतस्य प्रयोगस्य तत्र स्थितिर्नास्ति इत्युक्तवान्। अत्रग्रे एतद्विषये भाष्यकारः कथयति सकृतादेशे अभ्यावृत्तिग्रहणं निवर्त्यम्। यदा एक शब्दस्य स्थाने सकृत इति आदेशः भवति तदा अभ्यावृत्ति ग्रहणस्य निवृत्तिः कार्यः। किं प्रयोजनं किमर्थं निवृत्तिः कार्यः? पुनः पुनः आवृत्तिः अभ्यावृत्तिः उच्यते। न च एकस्य पुनः पुनः आवृत्तिर्भवति एकस्य पुनः पुनः आवृत्तिर्न भवति इति अत्र समाहितं भगवता भाष्यकारेण। अत्र कैयटः किंचित विचारयति। सः कथयति अभ्यावृत्ति गणने सकृत शब्दस्य असामर्थ्यात् पुनः पुनः आवृत्ति क्रियायाः अभ्यावृत्तिः तद्गणने वर्तमानात् संख्या शब्दात् कृत्वसुच इत्येवं पूर्व सूत्रार्थम् आश्रित्य इदं कथ्यते। यदा तु अभिमुखी वृत्तिः अभ्यावृत्तिः जन्म लक्षणोच्यते तदा तद्निवृत्तौ अपि दोषाभावः। अस्मिन् पक्षे धात्वर्थस्य अनुवादकः आङ् वर्तते यया यथा अधिपरि अनर्थको एव रूपेण। अत्र प्रश्नः यः भवति सकृतादेशभवृत्तिग्रहणं निवृत्त्यर्थं किं प्रयोजनं। तो किं प्रयोजनम् इति विषये यः प्रश्नः तद्विषये काशिकाकारः कैयटः कथयति अभिमुखी प्रवृत्तिः अभ्यावृत्तिः इत्यर्थे तु दोषः न भवति। अर्थात् अत्र अभ्यावृत्तित्यस्य अर्थः करणीयः अभिमुखी प्रवृत्तिः अत्र दोषः न भवति इति मत्वा अत्र प्रश्नः। अग्रे तावत् यः भाष्यक ग्रन्थः वर्तते न च एकस्य पुनः पुनः आवृत्तिः भवति अभ्यावृत्तिः ननु च एकस्यैव पुनः पुनः आवृत्तिः यथा पंच कृत्वा भुङ्क्ते एकैव अत्र भुजि क्रिया निवृत्ति भेदा आख्यातेन कथ्यते। तस्याः पंचवृत्तयः पंचावृत्तयः पंचसंख्यया गण्यन्ते तर्हि अभ्यावृत्तिः भवति। तदा उच्यते कथनं तु भवतां सत्यमेव किन्तु अत्रार्थः तस्य भिन्नः। न च एकस्य पुनः पुनः आवृत्तिर्भवितुमर्हति। यः सकृत भुङ्क्ते इति भोजनम् एक कालं विवक्षितं तस्य एक शब्दवाच्यस्य कालभेदात् अलभ्य लब्ध भेदस्य पुनः आवृत्त्यभावात् अभ्यावृत्तेः अभावः जायते। तो एवं अत्र विचारितवान् कैयटः एतद् ग्रन्थम्। अग्रे तावत् कैयटः कथयति एतद् विषये यत् अयं तु एतस्य मुख्यं तात्पर्यं वर्तते। न च एकस्य पुनः पुनः आवृत्तिर्भवति। ये सकृत भुङ्क्ते भोजनम् एक कालं विवक्षितं तस्य एक शब्दवाच्यस्य कालभेदात् अपि अलब्ध भेदस्य पुनः अत्र आवृत्त्याभावात् अभ्यावृत्त्यभावः तत्र यथा साधु पचति भवति इव एकं पक्षं भुङ्क्ते इत्यपि सकृत शब्द प्रयोगं विनैव तत्र स्यात् किन्तु अत्र तस्य बोधनार्थम् अत्र आवृत्तिः क्रियते। अतएव अत्र भाष्यकारः कथयति न चैवम् अत्र क्षम्यतां तो अत्र अयं तु अत्रार्थः न चैकस्य पुनः पुनः आवृत्तिर्भवति। यः सकृत भुङ्क्ते इति भोजनकालमेव विवक्षितं तस्य एक शब्दवाच्यस्य कालभेदादपि अलब्धभेदस्य पुनः आवृत्त्यभावादपि अभ्यावृत्ति वाच्यस्य च अत्र पुनः आवृत्त्यभावात् अभ्यावृत्त्यभावः
तत्र यथा साधु पचति भवति एवं एकम भुंक्ते इति प्राप्ते सकृत शब्द प्रयोगार्थम एतत् सूत्रम विद्यते एवं व्याख्यातवान् अत्र कैयटः कश्चन एकदेशी अत्र विचारयति सा कथयति अथ क्रियाग्रहणम अनुवर्तते उताहो न अत्र क्रियाग्रहण से आवृत्ति करणीया वा न वर्तते तत्र प्रश्नः भवति अनुवृत्ति क्रियते चेत् तर्हि तस्य किं प्रयोजनं स्यात् किं चार्थो अनुवृत्त्या अत्र भाष्यकारः समाधाति बाढम् अर्थः अत्र अर्थः आवश्यकः वर्तते इह मा भूत एको भुङ्क्ते इति प्रयोगः न स्यात् अत्र अत्रार्थ एको भुङ्क्ते इत्यत्र सकृत् शब्दः सकृदात् इत्यादेशः अत्र न भवेत् नाम यतोहि अनेको भुङ्क्ते इति तन्निवृत्त्यर्थम् एक शब्द प्रयोगः अत्र वर्तते अथ अनुवर्तमाने क्रियाग्रहणे इह कस्मान् न भवति एकः पाकः अत्र अनुवर्तमानेपि क्रियाग्रहणे इह तत्र एकः पाकः इत्यत्र कथं न भवति इति प्रश्नः जायते यतोहि तूर्णवणु क्रियायां क्रियार्थायाम् इत्यादौ क्रियाभेदेषु पाकादेः ग्रहणं भोक्तुं पाकः इत्यादि सिद्ध्यर्थं तथा इहापि अत्र स्यात् तदा उच्यते पूर्वयोश्चापि योगयोः कस्मान्न भवति द्वौ पाकौ त्रयः पाकाः चत्वारः पाकाः पञ्च पाकाः 10 पाकाः इत्यत्र कथं न भवति उच्यते नैतत् क्रियागणनम् अत्र क्रियायाः गणनं नास्ति अपि तु द्रव्यस्य गणनं वर्तते कथं क्रियावृत्तिगणनं नास्ति भवान् वदति उच्यते कृत अभिहितः भावः द्रव्यवत् प्रकाशते कृत प्रत्ययान्तेन विहितः भावः पदार्थः द्रव्यवत् प्रकाशते द्रव्यम् अर्थं मुख्यतया कथयति इत्यर्थः तो इहापि तर्हि द्रव्य गणनात् न प्राप्नोति इहापि तर्हि द्रव्यस्य गणना वर्तते इति कृत्वा अत्र न भवति इहापि तर्हि द्रव्य गणनात् न भवति सकृत भुङ्क्त्वा सकृत भोक्तुम् अत्र भवतु वर्तते पूर्वयोश्चापि योगयोः विषय अत्र उच्यते द्विर्भोक्त्वा त्रिर्भोक्त्वा एवं तत्र स्वरूपं तस्य भवतु वर्तते पूर्वयोश्चापि योगयोः द्विर्भुक्त्वा द्विर्भोक्तुं द्विर्भुक्त्वा त्रिर्भोक्तुं एवं एतस्य विषय अत्र चिन्तनं वर्तते यत् पूर्वयोश्च योगयोः अत्र द्विर्भुक्ता द्विर्भोक्तुं त्रिर्भुक्ता त्रिर्भोक्तुं पञ्च कृत्वा भुक्त्वा पञ्च कृत्वा भोक्तुं 10 कृत्वा भोक्त्वा 10 कृत्वा भोक्तुम् इत्यादि द्रव्य गणनात् अत्र न प्राप्नोति एवं रूपेण भूयान् विचारः अत्र वर्तते यतोहि अत्र अपरोपि विचारः सम्यक्तया कैयटेन नागेशभट्टेन भाष्य दृशात्र कृतं वर्तते तस्य विवेचनं समयः अपेक्षते इति कृत्वा अत्र विरम्यते सर्वेभ्यो नमः जयतु संस्कृतं जयतु भारतम्।